हरे कृष्णा श्रीनारायणीयम् दशकम् नूर केशादिपादवर्णनम् अग्रे पश्यामि तेजो निभिडतर कलायावली लोभनीयम् पीयूषाप्लावितोऽहम् तदनु तदुतरे दिव्यकैशोरवेशम् तारुण्यारम्भरम्यम् परमसुखरसास्वाद रोमाञ्चिताङ्गै आवीतं नारदादी विलसतुपनिषत् सुन्दरी मण्डलैश्च नीलाभं कुञ्चिताग्रं घनममलतरं संयतं चारुभङ्ग्या रत्नोतं साभिरामं वलयितमुदयचन्द्रकैपिञ्जरजालै मन्दारश्रीनिवीतं तव पृथुखभरी भारमालोकयेऽहम् स्निग्धश्वेतोर्ध्वपुण्ड्रामपि च सुललिता फालभालेन्दुवीधिम् हृद्यं पूर्णानुकम्भार्णवमृदुलहरी चञ्चलभ्रूविलासै आनीलस्निग्धपक्ष्मावलिपरिलसितं नेत्रयुग्मं विभूते सान्द्रच्छायं विशालुरुणकमलधलाकारम् आमुक्ततारम् कारुण्यालोकलीला शिशिरितभुवनं क्षिप्यतं मय्यनाधे उत्तुङ्गोल्लासिनासं हरिमणिमुकुर प्रोल्लसद्घण्डपाळी व्यालोलत्कर्णपाशाञ्चितमकरमणि कुण्ठलद्वन्द्वदीप्रम् उन्मीलद्धन्दपङ्क्तिस्फुरधरुणधरच्छाय बिम्भादरान्द प्रीतिप्रस्यन्ति मन्दस्मितमधुरतरं वक्त्रमुद्भासतां मे बाहुद्वन्देन रत्नोजलवलयभृता शोणपाणिप्रवाळे नोपातं वेणुनाली प्रसृतनखमयूखाङ्गुली सङ्कशारा कृत्वा वक्त्रारविन्दे सुमधुरविकस द्रागमुद्भाव्यमानै शब्दब्रह्मामृतैस्त्वं शिशिरिदभुवनै सिञ्च मे कर्णवीधिम् उल्सर्पत्कौस्तुभश्रीततिभिररुणितं कोमलं कण्ठदेशम् वक्षश्रीवल्सरम्यं तरलतरसमुदीप्रहारप्रदानम् नानावर्णप्रसूनवलिकिसलैनीं वन्यमालां विलोल लोलम्भां लम्भमानां उरसितव तथा भावये रत्नमालां अङ्गे पञ्चाङ्गरागै अतिशयविकसत् सौरभाकृष्टलोकम्
लीननेकत्रिलोकी विततिमपि कृशा बिभ्रतं मध्यवल्लिं शक्राश्मन्यस्ततप्तो ज्वलकनघनिभं पीतचेलं ददानम् ध्यायामो दीप्ररश्मिस्फुट मणिरशना किङ्गिणीमण्डितं त्वाम् ऊरुचारु तवोरुघनमसृणरुचौ चित्तचूरौ रमाया विश्वक्षोपं विशङ्ग्यध्रुवमनिशमुभौ पीतचेलावृताङ्गौ आनम्राणां पुरस्ताद् निसनदृदसमस्तार्तपालीसमुद्घ चायं जानुद्वयं च कृमपृथुलमनोज्ञे च जङ्गे निषेवे मञ्जीरं मञ्जुनाथैरिव पदभजनं श्रेय इत्यालपन्दम् पादाग्रं भ्रान्तिमच्छत् प्रणतजनमनोमन्थरोधारकूर्मम् उत्तुङ्गाताम्रराजनगरहिमगरच्चोत्स्नयाचाश्रितानां सन्तापत्वान्दहन्द्रीं ततिमनुकलये मङ्गलामङ्गुलीनां योगीन्द्राणां त्वदङ्गेष्वधिगसुमधुरं मुक्तिभाजां निवासो भक्तानां कामवर्ष द्युतरिकिसलयं नाधते पादमूलम् नित्यं चित्तस्थितं मे पवनपुरते कृष्णा कारुण्यसिन्धो कृष्णा कारुण्यसिन्धो हृत्वा निःशेषतापान् प्रदिशदु परमानन्द सन्तोहलक्ष्मी अज्ञात्वा ते महत्त्वं यदिह निगदितं विश्वनादक्षमेधा स्तोत्रं चैतत् सहस्रोत्तरमधिगतरं त्वत्प्रसादाय भूयात् द्वेता नारायणीयं श्रुदिषु च जनुषा स्तुत्यता वर्णनेन स्फीतं लीलावतारै इतमिह कुरुधा आयुरारोग्यसौख्यम्।